श्रीगणेशाय नमः। अथ लक्ष्मीनारायण स्तोत्र। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्।
राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्
गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम् नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्।
त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम् नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्।
न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम् नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म
व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः
सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्
ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम् नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं
मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम् नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अथ लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। अथ सप्तश्लोकी गीता पाठः। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलम् नाम सहस्रेण केशवोऽर्जुनमब्रवीत्
शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम् अथ लक्ष्मीनारायण स्तोत्रम् श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे अथ सप्तश्लोकी गीता पाठः ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयां समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः अथ श्री लघु विष्णु सहस्रनाम स्तोत्रम् अलम नाम सहस्रेण केशवोऽर्जुनमब्रवीत् शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा
अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत् क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम् उद्धृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्।